श्री एकदन्तस्तोत्रम् ग्रत्समदवाच मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भृगवादयश्च योगीन्द्रा एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्ते नेमुरादरात् तुष्टुबुर्हर्ष संयुक्ता एकदन्तं गजाननं देवर्षयाऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽमचिन्त्यबोधम् अथादिमध्यान्तविहीनमेकम् तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेश मभेदभेदादिविहीनमाद्यम् यदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः समाधिस्थं हृदि रोगिणां तु प्रकाशरूपेण विभान्तमेवं सदा निरालम्बसमाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं प्रकृत्यमायां विविधस्वरूपं सुवीर्यकं तत्र ददाति यो यै तमेकदन्तं शरणं व्रजामः यदीयवीर्येण समर्थभूतं स्वमायया संरचितं च विश्वं तुरीयकं ह्यात्मकवेत्ति संज्ञं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ता धर्मेकदन्तं गुणेश्वरं यं गुणबोधितारम् भजन्ताद्यं तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितनादकेन सुसुप्तिसंज्ञं रचितं जगद्वै समानरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया प्रभूतं द्विभावमादौ तमसा विभातम् अनेकरूपं च तथैकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितकेन सृष्टं सुसूक्ष्मभावं जगदेकसंस्थं सुसात्विकं स्वप्नमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तत्स्वप्नमेवं तपसा गणेश सुसिद्धिरूपं द्विविधं बभूव सदैकरूपं कृपया च ते तमेकदन्तं शरणं व्रजामः त्वदाज्ञया तेन सदा हृदिस्था तथा सुसृष्टं जगदंसरूपम् विभिन्नजाग्रन्मयमाप्रमेयम् तमेकदन्तं शरणं व्रजामः तदेव जाग्रद्रजसा विभातम् विलोकितं त्वत्
कृपया स्मृतेश्च बभूव भिन्नं च सदैकरूपम् तमेकदन्तं शरणं व्रजामः तदेव सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यम् धिया प्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः सर्वे ग्रहाभानि यदा ज्ञया च प्रकाशरूपाणि विभान्ति खेवै भ्रमन्ति नित्यं स्वविहारकार्यात् तमेकदन्तं शरणं प्रपद्ये त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णु त्वदाज्ञया संहरको हरो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया भूस्तु जले प्रसंस्था यदाज्ञयापः प्रवहन्ति नद्या सती असंस्थश्च कृता समुद्रा तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणादिविस्था यच्छन्ति वै कर्मफलानि नित्यम् यदाज्ञया शैलगणा स्थिरा वै तमेकदन्तं शरणं प्रपद्ये यदाज्ञया शैलाधरो वै यदाज्ञया मोहदयेव कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर्यदाज्ञयाग्निर्जठरादिसंस्था यदाज्ञयेदं सचराचरं च तमेकदन्तं शरणं व्रजामः तदन्तरिक्षं स्थितमेकदन्तं त्वदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदिबोधकं त्वां तमेकदन्तं शरणं व्रजामः सुयोगिनो योगबलेन साध्यं प्रकुर्वते कास्तवने समर्था अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गुत्समदुवाच एवं स्तुत्वा गणेशानां देवाः समुनयः प्रभुं तूष्णीं भावं प्रपद्यैव न ऋतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा देवर्षीणां स्तवेन वै एकदन्तो महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच स्तोत्रेणाहं प्रसन्नोऽस्मि सुराः सर्षिगणाः खलु ऋणध्वं वरदोऽहम्बो दास्यामि मनसीप्सितं भवत्कृतं मदीयं यत् स्तोत्रं प्रीतिप्रदं च तत् भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम् यद्यदिच्छति तद्वै प्राप्नोति स्तोत्रपाठकः पुत्रपौत्रादिकं सर्वं कलत्रं धन्यधान्यकं गजास्वादिकमत्यन्तं राज्यभोगादिकं ध्रुवं भुक्तिं मुक्तिं च योगं वै
लभते शान्तिप्रदायकम् मरणोच्चाटनादीनि राज्यबन्धादिकं च यत् पृठतां शृण्वतां नृणां भवेत्तद्बन्धहीनता 21वारं यः श्लोकानेवैकविंशतिं पठद्वै हृदि मां स्मृत्वा दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन्मर्त्य सर्वत्र विजयी भवेत् नित्यं यः पठति स्तोत्रं ब्रह्मीभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पातु भवन्ति च एवं तस्य वचा श्रुत्वा प्रहष्टा अमर्षयः ऊचुः सर्वे करपुटिर्भक्त्या युक्ता गजाननम् इति श्री एकदन्त स्तोत्रं सम्पूर्णम्।